गिरिस्वामी कन्यावराङ्गे वसन्तम् सुरस्वामिनं केलिरूपं हसन्तम् लघुस्थूलविघ्नं विनीनन्तमा सदानन्दरूपं गणेशं भजेऽहम्। अजं तुन्दिलं व्योमधर्मोपमेयम् वृषं दन्तपाणिं सुजातैकदन्तम् गले हस्तिकं नागयज्ञोपवीतम् सदानन्दरूपं गणेशं भजेऽहम्। विभुं निर्मलं शर्वपुत्रं सुरेशं शिवं शूलिवक्त्रा गणेशानमीशं कणत्किङ्किणीनालपादौ वहन्तं सदानन्दरूपं गणेशं भजेऽहम्। दौर्वेष्टितं विघ्नविध्वंसुवर्गैः सुरैर्मण्डितैर्यज्ञयज्ञोत्तमाङ्गम् गुणातीतं व्यक्तमेकं तुरीयं सदानन्दरूपं गणेशं भजेऽहम्। नरं सिन्धुरं पञ्चवक्त्रं विचित्रं वयोयोगिनं भोगनाथं महेशं करं कारिणं कामिनं नागरूपं सदानन्दरूपं गणेशं भजेऽहम्। मुदाहायनं लोककर्तारमाद्यं लसत्केतुना बद्धहस्तैकपोतं सदौमालिनं देवलोकैकपूतं सदानन्दरूपं गणेशं भजेऽहम्। जगत्कारणं तर्कवेदान्तवेद्यं मुदा योगगम्यं विशुद्धाट्टहासं शरण्यं वरेण्यं विशुद्धं तमाचं सदानन्दरूपं गणेशं भजेऽहम्। प्रिया सिद्धिभाजे धिया वामभागे लसन्मान्द्विका वामदेवं त्रिनेत्रम् अमोघं सुरेशं महेशानमीशं सदानन्दरूपं गणेशं भजेऽहम्। गिरिस्वामी कन्यावराङ्गे वसन्तं सुरस्वामिनं केलिरूपं हसन्तं लघुस्थूलविघ्नं विनीनन्तमा सदानन्दरूपं गणेशं भजेऽहम्। अजं तुन्दिलं व्योमधर्मोपमेयम्। वृषं दन्तपाणिं सुजातैकदन्तम्। गले हास्तिकं नागयज्ञोपवीतम्। सदानन्दरूपं गणेशं भजेऽहम्। विभुं निर्मलं शर्वपुत्रं सुरेशं। शिवं शूलिवक्त्रा गणेशानमीशम्। कणत्किङ्किणी नालपादौ वहन्तं। सदानन्दरूपं गणेशं भजेऽहम्। दौर्वेष्टितं विघ्नविध्वंसुवर्गैः। सुरैर्मण्डितैर्यज्ञयज्ञोत्तमाङ्गम्। गुणातीतं व्यक्तमेकं तुरीयम्। सदानन्दरूपं गणेशं भजेऽहम्। नरं सिन्धुरं पञ्चवक्त्रं विचित्रम्। वयोयोगिनं भोगनाथं महेशं। करं कारिणं कामिनं नागरूपं। सदानन्दरूपं गणेशं भजेऽहम्। मुदाहायनं लोककर्तारमाद्यं। लसत्केतुना बद्धहस्तैकपोतं। सदौमालिनं देवलोकैकपूतं। सदानन्दरूपं गणेशं भजेऽहम्। जगत्कारणं तर्कवेदान्तवेद्यं। मुदा योगगम्यं विशुद्धाट्टहासं। शरण्यं वरेण्यं विशुद्धं तमाचं। सदानन्दरूपं गणेशं भजेऽहम्। प्रिया सिद्धिभाजे धिया वामभागे। लसन्मान्द्विका वामदेवं त्रिनेत्रम्। अमोघं सुरेशं महेशानमीशं। सदानन्दरूपं गणेशं भजेऽहम्। इति श्रीगणेशाष्टकं सम्पूर्णम्। गिरिस्वामी कन्यावराङ्गे वसन्तम्। सुरस्वामिनं केलिरूपं हसन्तम्। लघुस्थूलविघ्नं विनीनन्तमा। सदानन्दरूपं गणेशं भजेऽहम्। अजं तुन्दिलं व्योमधर्मोपमेयम्। वृषं दन्तपाणिं सुजातैकदन्तम्। गले हास्तिकं नागयज्ञोपवीतम्। सदानन्दरूपं गणेशं भजेऽहम्। विभुं निर्मलं शर्वपुत्रं सुरेशं। शिवं शूलिवक्त्रा गणेशानमीशम्। कणत्किङ्किणीनालपादौ वहन्तम्। सदानन्दरूपं गणेशं भजेऽहम्। दौर्वेष्टितं विघ्नविध्वंसुवर्गैः। सुरैर्मण्डितैर्यज्ञयज्ञोत्तमाङ्गम्। गुणातीतं व्यक्तमेकं तुरीयम्। सदानन्दरूपं गणेशं भजेऽहम्। नरं सिन्धुरं पञ्चवक्त्रं विचित्रम्। वयोयोगिनं भोगनाथं महेशम्। करं कारिणं कामिनं नागरूपम्। सदानन्दरूपं गणेशं भजेऽहम्। मुदाहायनं लोककर्तारमाद्यम्। लसत्केतुना बद्धहस्तैकपोतम्। सदौमालिनं देवलोकैकपूतम्। सदानन्दरूपं गणेशं भजेऽहम्। जगत्कारणं तर्कवेदान्तवेद्यं। मुदा योगगम्यं विशुद्धाट्टहासं। शरण्यं वरेण्यं विशुद्धं तमाचं। सदानन्दरूपं गणेशं भजेऽहम्। प्रिया सिद्धिभाजे धिया वामभागे। लसन्मान्द्विका वामदेवं त्रिनेत्रम्। अमोघं सुरेशं महेशानमीशम्। सदानन्दरूपं गणेशं भजेऽहम्। गिरिस्वामिकन्यावराङ्गे वसन्तम्। सुरस्वामिनं केलिरूपं हसन्तम्। लघुस्थूलविघ्नं विनीनन्तमा। सदानन्दरूपं गणेशं भजेऽहम्।